श्रीहनुमत्स्तोत्रम् अञ्जनातनयं वीरं रामसेवापरायणं सुग्रीवसचिवं वन्दे सुखोत्तीर्णमहोदधिं गोष्पदीकृतवारासिं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे नीरात्मजम् अञ्जनानन्दनं वीरम् जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्यसिन्दोः सलिलं सलिलं यक्षोकवाह्निं जनकात्मजायाः आदाय तेनैव ददाहलङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारिपरिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् हितेन्द्रियं बुद्धिमतां वरिष्ठं वाताद्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा नमामि बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणाद्भवेत् असाध्यसाधकस्वामीम् असाध्यं तव किं वद रामदूतकृपासिन्धो मत्कार्यं साधय प्रभो अञ्जनागर्भसम्भूतो वायुपुत्रो महाबलः कुमारो ब्रह्मचारी च तस्मै श्रीहनुमते नमः महाव्याकरणाम्बोधि मन्तमानसमन्धरं कवयन्तं रामकीर्त्य हनुमन्तमुपाश्स्महे